वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम महादेवी विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। भगवते गोत्रस्वायाम् उत्तारति अरुश्रीनिवासं नामधेयस्य गोत्रस्वायाम् उत्तारति अरुश्रीनिवासं नामधेयस्य अवतल गोत्रस्वायां पूर्ववर्णी नक्षत्रे लक्ष्मी नरसिंह नामधेयस्य कौण्डिन्य गोत्रस्य पूर्ववर्णी नक्षत्रे आमण्डाल नाम्न्याः अस्य यजमानस्य कुटुम्बस्य अत्रे गोत्रोस्वायां पूर्ववर्णी नक्षत्रे तेजस नरे नामधेयस्य श्रीन्दी नाम्न्याः अस्य यजमानस्य कुटुम्बस्य गोविन्दाय गोपी जनवल्लभाय पराय परमेशाय परमात्मने ओम नमो भगवते महासुदर्शनाय दीप्तिने ज्वालावृताय सर्वक्षोभनाय ब्रह्मणे वदनविषये साधरारुणे ओम कृष्णाय गोविन्दवल्लभाय वराय वरपुरुषाय परमात्मने ओम नमो भगवते महासुदर्शनाय ज्वालावृताय सर्वक्षोभनाय ब्रह्मणे वदनविषये सहस्रारुणे ओम सहस्रारुणे ओम सहस्रारुणे ओम सहस्रारुणे ओम सहस्रारुणे ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नो शंकर प्रचोदयात्। ओम षोडशे मुखं महाविष्णुं जलन्तमंगलतोमुखं प्रसन्नं भीषणं भद्रमर्त्यमृत्युमाम्यहम्। ओम वज्रखाय विद्महे दीक्षणंशाय धीमहि तन्नो नारसिंहः प्रचोदयात्। ओम महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम धनुर्धराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। ओम महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो नीला प्रचोदयात्। ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वमय विनाशाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। ओम श्री ह्रीं कमले कमलालये प्रसीद प्रसीद सहसौभाग्यं देहि देहि। ओम श्री महालक्ष्मी नमः। ओम यक्षराजाय विद्महे वैष्णवाय धीमहि तन्नो कुबेर प्रचोदयात्। ओम तत्पुरुषाय विद्महे स्वयंभक्षाय धीमहि तन्नो गरुड प्रचोदयात्। ओम वायुपुत्राय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात्। हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रवान् शतोभिः विश्वगो विश्वात् अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यश्शव्यं पुराणदशवशेषाणः यतन्नेनाविलोकति एतावानस्य महिमा अतलोक्यायास्य पुरुषः पादोऽस्य विश्वाभूतानि कृपादस्यां हृदङ्गिरि कृपादोद्भवदयि पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं यक्रामते शासनानशने अभि तस्मात् विराजयाता विराजो अधिपुरुषः सदानो अध्यरिष्ठता पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञमकर्मता वसन्तो अस्यासीलाभ्यं ग्रीष्म इत्नः शरत्सविः सप्तास्यासनं परिधय त्रिशब्दसविदः कृताः देवा यज्ञं कर्माणाः अपत्नं पुरुषं पशुं तैयज्ञं बलिः शिष्टोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्ता साध्यार्षयशये तस्मात् यज्ञात् सर्वभूतः समृद्धं वृषदाख्यं पशोरुष्टाहं क्षचक्रेवायज्ञाने आरण्याक्षये तस्मात् यज्ञात् सर्वभूतः त्रिचरसामानि यज्ञे छन्दाहुंसि तस्मात् यजुस्तस्मादजायता तस्मादश्वाजायन्ता ये केचोभया ततः आवो हविद्ये तस्मात्
तस्माज्जाता अजावयः यत्पुरुषं यतगुरु अतिताव्यकल्पयन् मुखं किमस्य कौ बाहु काभूरुपादावुष्येदे ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूरुतरस्य यद्वैश्यः पद्याजुं श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुषो सूर्यो अजायत मुखान्विन्दश्चाग्निश्च प्राणाच्वायुरजायत नाभ्यासीदन्तरिक्षं शेष्णाभ्यौ समवर्तता पद्भ्यां भूमिं द्विचतुस्रोत्रात् तथा लोकान् अकल्पयन् वेदागमेनं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचितिर्धीरः नामानि विद्भाविनन्यदास्तेः जाता पुरस्तात्यमुता जहार शक्रप्रविद्वान् प्रतिसहस्रः तमेवं विद्वानमृतैः भवति नान्यस्पन्था अयनाय विद्यते यज्ञेन यज्ञमयदन्तदेवाः तानि धर्माणि कृतवान्यासन् देहनाथं महिमानः सतन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भुतः सम्भूतपृथिव्यैरसाश्च विश्वधर्मनमवर्ततादि तस्य द्रष्टा विदधत्रूपमेधि तत्पुरुषस्य विष्णुमायामग्रेः वेदाधनेरं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यणाय प्रजापतिस्तरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां मदविश्यन्ति वेगसः यो देवे पुष्पातपति यो देवानां पुरोहितः भूर्भो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्निरेदत ब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा अषण्मषेः क्रीश्यते लक्ष्मी च वन्योः अहोरात्रे रात्रे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मणिषाणा अभं मणिषाणा सर्वं मणिषाणा ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरिः ॐ।